పరమేశ్వరుని యొక్క ఆశీర్వాదంతో వేద వేదస్వాధ్యాయం అంటే పారాయణం మంత్రపారాయణం పారాయణం ఓం విశ్వాని దేవసవితరు దురుతాని పరాసు యద్భద్రం తన్న తువృత రుతే तन्मी मन शिव ओम ये नेधम भूतम भुवनम भविष्य सर्गृहतमृते नर्व यस्थाते सप्त होता कन्मी मन शिव संकल्पमस्तु ओ

रश्वानि वयन्मनुष्यान्नियते भीषुभिर्वाजिन इव प्रतिष्ठं यदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु ॐ सनः पवस्

भयं नो अस्तु ॐ अभयं मित्रमभयममित्रा दभयं ज्ञातादभयं परोक्षात् अभयं, परोक्षा। अभयं नक्तमभयं दिवानः सर्वा आशा मम मित्रं भवन्तु इति शान्तिप्रकरणं सम्पूर्णं कलिष्यति कलि Ah. Então,